तत्त्वविवेकः कः आत्मा सत्यं तदन्यत् सर्वमित्येति। आत्मा कः स्थूलसूक्ष्मकारणशरीरात् व्यतिरिक्तः पञ्चकोशातीतः सन् अवस्थात्रयसाक्षी सच्चिदानन्दस्वरूपः सन् यस्तिष्ठति स आत्मा। स्थूलशरीरं किं पञ्चीकृतपञ्चमहाभूतैः कृतं सत्कर्मजन्यं सुखदुःखादिभोगायतनं शरीरं जायते अस्ति वर्धते विपरिणमते अपक्षीयते विनश्यतीति षड्विकारवत् एतत् स्थूलशरीरम्। सूक्ष्मशरीरं किम् अपञ्चीकृतपञ्चमहाभूतैः कृतं सत्कर्मजन्यं सुखदुःखादिभोगसाधनं पञ्चज्ञानेन्द्रियाणि पञ्चकर्मेन्द्रियाणि पञ्चप्राणादयः मनश्चैकं बुद्धिश्चैका एवं सप्तदशकलाभिः सह यत्तिष्ठति तत् सूक्ष्मशरीरम्। श्रोत्रं त्वक् चक्षुः रसनाघ्राणमिति पञ्चज्ञानेन्द्रियाणि श्रोत्रस्य दिग्देवता त्वचो वायुः चक्षुषः सूर्यः रसनाया वरुणः घ्राणस्य अश्विनौ इति ज्ञानेन्द्रियदेवताः। श्रोत्रस्य विषयः शब्दग्रहणं त्वचो विषयः स्पर्शग्रहणं चक्षुषो विषयः रूपग्रहणं रसनाया विषयः रसग्रहणं घ्राणस्य विषयः गन्धग्रहणम् इति। वाक्पाणिपाद पायूपस्थानीति पञ्चकर्मेन्द्रियाणि वाचो देवता वह्निः हस्तयोरिन्द्रः पादयोर्विष्णुः पायोर्मृत्युः उपस्थस्य प्रजापतिः इति कर्मेन्द्रियदेवताः। वाचो विषयः भाषणं पाण्योर्विषयः वस्तुग्रहणं पादयोर्विषयः गमनं पायोर्विषयः मलत्यागः उपस्थस्य विषयः आनन्द इति। कारणशरीरं किम् अनिर्वाच्य अनाद्यविद्यारूपं शरीरद्वयस्य कारणमात्रं सत् स्वस्वरूपाज्ञानं निर्विकल्पकरूपं यदस्ति तत् कारणशरीरम्। अवस्थात्रयं किम् जाग्रत्स्वप्नसुषुप्त्यवस्थाः जाग्रदवस्था का श्रोत्रादिज्ञानेन्द्रियैः शब्दादिविषयैश्च ज्ञायते इति यत् सा जाग्रदवस्था स्थूलशरीराभिमानी आत्मा विश्व इत्युच्यते। स्वप्नावस्था केति चेत् जाग्रदवस्थायां यद्दृष्टं यच्छ्रुतं तज्जनितवासनया निद्रासमये यः प्रपञ्चः प्रतीयते सा स्वप्नावस्था। सूक्ष्मशरीराभिमानी आत्मा तैजस इत्युच्यते। अतः सुषुप्त्यवस्था का
अहं किमपि न जानामि सुखेन मया निद्रानुभूयत इति सुषुप्त्यवस्था कारणशरीराभिमानी आत्मा प्राज्ञ इत्युच्यते। पञ्चकोशाख्ये अन्नमयः प्राणमयः मनोमयः विज्ञानमयः आनन्दमयश्चेति। अन्नमयः कः? अन्नरसेनैव भूत्वा अन्नरसेनैव वृद्धिं प्राप्य अन्नरूपपृथिव्यां यद्विलीयते तदन्नमयः कोशः स्थूलशरीरम्। प्राणमयः कः? प्राणाद्याः पञ्चवायवः वागादीन्द्रियपञ्चकं प्राणमयः कोशः। मनोमयः कोशः कः? मनश्च ज्ञानेन्द्रियपञ्चकं मिलित्वा यो भवति स मनोमयः कोशः। विज्ञानमयः कः? बुद्धिज्ञानेन्द्रियपञ्चकं मिलित्वा यो भवति स विज्ञानमयः कोशः। आनन्दमयः कः? एवमेव कारणशरीरभूत अविद्यास्तमलिनसत्त्वं प्रियादिवृत्तिसहितं सत् आनन्दमयः कोशः। एतत् कोशपञ्चकं मदीयं शरीरं मदीयाः प्राणाः मदीयं मनश्च मदीया बुद्धिः मदीयं ज्ञानमिति स्वेनैव ज्ञायते। तद्यथा मदीयत्वेन ज्ञातं कटककुण्डलगृहादिकं स्वस्मात् भिन्नं तथा पञ्चकोशादिकं स्वस्मात् भिन्नं मदीयत्वेन ज्ञातम् आत्मा न भवति। आत्मा तर्हि कः? सच्चिदानन्दस्वरूपः सत् किं कालत्रयेऽपि तिष्ठतीति सत्। चित् किं ज्ञानस्वरूपः आनन्दः कः? सुखस्वरूपः। एवं सच्चिदानन्दस्वरूपं स्व आत्मानं विजानीयात्।